ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। मम नाम राणी लक्ष्मीनरसिंहशास्त्री इति। अहं तिरुपतिस्थ राष्ट्रीयसंस्कृतविद्यापीठे व्याकरणविभागे आचार्यरूपेण कार्यं कुर्वन् अस्मि। इदानीं नागेशभट्टविरचिते लघुमञ्जूषा ग्रन्थे लक्षणाप्रकरणम् अधिकृत्य तृतीयः पाठः इदानीं प्रचाल्यते। इतः पूर्वस्मिन् पाठे लक्षणानाम किं भवति, लक्षणायाः लक्षणं किं, लक्षणा कुत्र स्वीक्रियते इत्येते अंशाः निरूपिताः सन्ति। अनन्तरं लक्षणाविषये नैयायिकानाम् अभिप्रायः कः, तेषाम् अभिप्रायं स्वीकृत्य पदे एव लक्षणा स्वीक्रियते चेत् तर्हि गभीरायां नद्यां घोषः इत्यत्र कथं लक्षणा प्रवर्तते इति मीमांसकाः वाक्ये लक्षणां स्वीकृतवन्तः। एवञ्च पदे लक्षणां स्वीकृत्य नैयायिकाः, वाक्ये लक्षणां स्वीकृत्य मीमांसकाः प्रवृत्ताः। तदनन्तरं व्याकरणमतरीत्या नागेशेन तद्धर्मारोपः एव लक्षणा भवति इति यावन्रूपेण नागेशेन नूतनं लक्षणं प्रतिपादितं वर्तते। तस्य उदाहरणान्यपि नागेशेन प्रदर्शितानि वर्तन्ते, समन्वयोऽपि कृतः। अत्र एतादृशलक्षणस्य स्वीकारे गौतमादीनां महर्षीणामपि अनुमोदः वर्तते इति निरूपयितुम् ततः प्रयत्नं कृतवान्। तत्र गौतमः महर्षिः न्यायदर्शने सहचरणस्थानतादर्थ्यवृत्तमानधारणसामीप्य योगसाधनाधिपत्येभ्यः इत्यादि सूत्रे अतद्भावेऽपि तदुपचारः इति प्रयुक्तवान्। अत्र अतद्भावेति पदस्य तस्य नाम शब्दस्य भावः धर्मः नाम प्रवृत्तिनिमित्तं तद्भावः, न तद्भावः तद्भावः, अतद्भावेपि नाम प्रवृत्तिनिमित्त अभावेपि इत्यर्थः। एवञ्च प्रवृत्तिनिमित्त अभावेपि तदुपचारः इति गौतममहर्षिणा निरूपितं। तर्हि उपचारः नाम कः इति चेत् भिन्नत्वेन प्रतीति विषययोः ऐक्यारोपणम् उपचारः। तदुपचारः नाम तच्छब्दव्यवहारः। एवञ्च प्रवृत्तिनिमित्त अभावेपि प्रवृत्तिनिमित्त आरोपेण तच्छब्दव्यवहारः भवति इति गौतमसूत्रस्य अर्थः। आरोपनिमित्तानि सहचरणादीनि तत्र निरूपितानि, यथा यष्टिः प्रवेशय, मञ्चाः क्रोशन्ति इत्यादि उदाहरणानि। यष्टिः प्रवेशय इत्यत्र संयोगादिसम्बन्धं पुरस्कृत्य साहचर्यात् यष्टित्वारोपो ब्राह्मणे क्रियते। एवं मञ्चत्वारोपः बालेषु तात स्यात् इत्यादीनि बहूनि उदाहरणानि इतः पूर्वम् अत्र निरूपितानि सन्ति। तत्र न्यायवार्तिकारोपि साहचर्यन्नाम यष्टिकया सम्बन्धः, तत्सम्बन्धः तु यष्टिकावान् इति तु मुख्य एव प्रयोगः। तस्मात् उपचारबीजम् अन्यद्वक्तव्यं। यष्टिकायां तावत् यष्टिकाशब्दः यष्टिकात्वजातिनिमित्तकः। तत्र संयुक्तसमवेतां जातिं ब्राह्मणे समवायेन अध्यारोप्य ब्राह्मणं यष्टिका इत्याह इत्यवोचत्। एवञ्च लक्षणास्थले सर्वत्रापि प्रवृत्तिनिमित्तमेव आरोप्यते इति अयम् अंशः गौतममहर्षिणा तथा न्यायवार्तिकारेण उभाभ्यामपि निरूपितः वर्तते। तत्र प्रवृत्तिनिमित्त आरोपादेव गौर्वाहिकः इत्यत्रापि साधारणधर्मजडत्वादिरूपेण निमित्तेन प्रवृत्तिनिमित्तारोपात् वाहिकस्य आरोपितगोत्वेन बोधः। लक्ष्यार्थबोधानन्तरं व्यञ्जनय मुख्यगवाभेदप्रतीतिः प्रयोजनम्। अभेदप्रतीतिरेव चमत्कारः। प्रथमं जडत्वज्ञानं, ततः गोत्वारोपः, ततः अभेदज्ञानं, तेन अतिजडो वाहिकः इति ज्ञानं।
गव्याभेदप्रतीतिरित्यस्य अतिजडत्वप्रतीतिरित्यर्थः। आद्यबोधने तु न चमत्कारः तस्मिन् भ्रमत्वज्ञानात्। तत्र आरोपादेव गौर्वाहिको जडः इत्यादौ पौनरुक्त्यं नास्ति जडत्वावच्छिन्ने लक्षणायाः अभावात्। तर्हि लक्ष्यमाणगुणैर्योगात् वृत्तेरिष्टातु गौणता इत्यस्य कः अर्थः इति चेत् एतया रीत्या एव लक्ष्यमाणगुणैर्योगात् वृत्तेरिष्टातु गौणता इत्यादेरपि अर्थः वक्तव्यो भवति। अत्र च लक्ष्यमाणाः नाम ज्ञायमानाः ये गुणाः जडत्वादयः तैर्योगात् सम्बन्धात् वृत्तेः गौणता इष्टा वृत्तेः गुणवृत्तिरितिव्यवहारः इति कारिकाभागव्याख्यानम्। लक्ष्यमाणगुणैर्योगादित्यत्र तृतीया प्रकृत्यादिभ्योपसंख्यानम् इति वार्तिकेन प्रवर्तते। अतः सम्बन्धार्थकत्वम् अत्र शङ्कास्पदं न भवति। अथवा गुणज्ञानात् प्रागेव गोवाहीकयोः अभेदबोधः गौर्वाहिकः इत्यत्र। तर्हि न च गौर्वाहिकः गौर्वाहिकोनेति भेदज्ञानस्य सत्वात् कथं तदुत्तरं गोवाहिकयोः शब्देन अभेदः प्रतिपाद्यते। यथा कथञ्चित् प्रतिपादनेपि तस्य ज्ञानस्य अप्रामाण्यज्ञानानास्कन्दितत्वापत्तिः परं दुर्वारा इति प्रष्टुं शक्यते। बाधज्ञानस्य अनुपपत्तिप्रतिसन्धानपूर्वक लक्षणाज्ञानजन्यशाब्दबोधे अप्रामाण्यज्ञानजनकत्वं नास्ति इत्येव नियमः स्वीकार्यः। ततश्च प्रकृते गोवाहिकयोः भेदज्ञानरूपबाधज्ञानस्यापि गौर्वाहिकः इति वाक्यश्रवणसमनन्तरं जातं यत् अनुपत्तिप्रतिसन्धानं तत्पूर्वकलक्षणाजन्यज्ञाने लक्षणाज्ञानजन्ये गोवाहिकयोः आरोपित अभेदान्वयबोधे अप्रामाण्यज्ञानाधायकत्वं नास्ति, अतः न अनुपपत्तिः। अयमेव प्रकारः भावनिर्देशेऽपि। घटो नित्यः इत्यादौ हि घटे नित्यत्वान्वयबोधस्य अतात्पर्यविषयत्वात् घटत्वे एव नित्यत्वस्य अन्वयबोधः उपादनीयः। स च घटत्वस्य स्वातन्त्र्येण उपस्थितेः अभावात् नाम पदार्थैकदेशत्वात् न घटते। अतस्तत्र तथाविध उपस्थित्यर्थं लक्षणाया अभावम् अङ्गीकर्तव्यम्। तदर्थञ्च घटत्वप्रकारक समवायसंसर्गक घटत्वविशेष्यकोपस्थितिः घटपदात् भवति इति वक्तव्यं। सा च आहार्यज्ञान आरोपरूपलक्षणैव भवति। अत्रैव अन्नं प्राणाः चन्दनं तुला इत्याद्युदाहरणसमूहोऽपि द्रष्टव्यः। इदानीम् आशंका जायते, ननु अपूर्वसाधनीभूतव्यक्तिमात्रस्य प्रोक्षणदर्शनात् व्रीहिन् प्रोक्षति इत्यनुपपन्नम् इति शंका जायते। तर्हि तत्र एवमुच्यते, व्रीहिन् प्रोक्षति इत्यादौ अपूर्वसाधनीभूतव्यक्तीनामेव तात्पर्यवशात् व्रीहिपदेन व्रीहित्वेन भानम्। एवं तत्प्रतिनिधिष्वपि व्रीहित्वम् आरोप्य व्रीहित्वेनैव तात्पर्यवशात् अपूर्वसाधनीभूत तत्प्रतिनिधिव्यक्तीनां भानं न तु अपूर्वसाधनत्वेन भानम्। अत्र सर्वत्र तत्तद्धर्मविशिष्टे शक्यतावच्छेदकधर्मारोपः। अतएव कचतस्त्रस्यति वदनं वदनात् कुचमण्डलं त्रसति मध्याद् बिभेति नयनं नयनादधरः समुद्वजति इत्यत्र राहुत्वविशिष्टे कचत्वारोपात् राहुत्वविशिष्टत्वात् त्रासोपपत्तिः कचत्वादिना राहुत्वविशिष्टस्य बोधात् न त्रासाद्यन्वय अनुपपत्तिः। अयं श्लोकः एवम् अर्थं बोधयति, कचतः त्रस्यति वदनं, कचतः नाम केशपाशात्, वदनं मुखं त्रस्यति उद्विग्नतां प्राप्नोति। यं वदनात् कुचमण्डलं त्रसति,
वदनं दृष्ट्वा कुचमण्डलं त्रसति उद्विग्नतां प्राप्नोति। यं मध्यात् बिभेति नयनं, मध्यप्रदेशात् नयनं नेत्रं बिभेति अत्यन्तं भीतिम् आप्नोति। नयनात् अधरः समुद्विजति, नयनं दृष्ट्वा अधरः अधरोष्ठः समुद्विजति भीतिं प्राप्नोति। अत्र एवं रूपेण सामान्यरूपेण अर्थः उच्यते चेत् परस्परम् असम्बन्धः एव प्रतीयते। यतः कचतः केशान् दृष्ट्वा वदनं किमर्थं भीतिं प्राप्नोति इति सन्देहो जायते। एवमेव वदनं दृष्ट्वा कुचमण्डलं किमर्थं भीतिं प्राप्नोति, एवं मध्यं दृष्ट्वा नयनं किमर्थं भीतं भवति, नयनात् अधरः किमर्थं भीतं भवति। एवं रूपेण परस्परम् असन्दर्भः अयं श्लोकः इति सामान्यरूपेण प्रतीयते। किन्तु अत्र श्लोकस्य अर्थः एवं वर्तते, कचतः त्रस्यति वदनं। कचतः नाम केशपाशात्, वदनं त्रस्यति। अत्र कचतः इत्यनेन साधारणकेशपाशाः दीर्घकेशपाशाः न स्वीक्रियन्ते, किन्तु राहुः केतुः इति द्वौ राक्षसौ वर्तेते। तयोः आकारः दीर्घसर्परूपः। स्त्रीणां केशपाशादिकं सर्परूपेण व्यवहरन्ति कवयः, तथा केशाः तावत् दीर्घाः भवन्ति चेत् तत्र सर्परूपेण तेषाम् आकारः भवति इति कृत्वा अतः तत्र सर्पत्वम् आरोप्यते। एवञ्च राहुकेतु उभयोः राक्षसोरपि आकारः भवति सर्पाकारः इति धिया कचतः इत्यनेन राहोः वदनं त्रस्यति। वदनं नाम मुखं, मुखस्य आकारः भवति प्रायशः कवयः वदन्ति चन्द्र इव मुखम् इति वदन्ति। अतः वदनेन अत्र वदनशब्देन वदनं न स्वीक्रियते, किन्तु चन्द्रः स्वीक्रियते। चन्द्रस्य ग्रहणं भवति, चन्द्रग्रहणम् इत्युच्यते। राहुकेतुवोः ग्रहणेन तत्र चन्द्रग्रहणं भवति। अतः इदानीं सर्पाकार राहुं दृष्ट्वा चन्द्रः अयं मां ग्रहीतुं शक्नोति इति भीतिं प्राप्नोति इत्यर्थे कचतः त्रस्यति वदनम् इति अयं प्रयोगः उपन्नः भवति। एवञ्च वदनम् इत्यस्य अर्थः मुखं न भवति, किन्तु चन्द्रः इति। चन्द्रः कं दृष्ट्वा बिभेति इति चेत् राहुं दृष्ट्वा बिभेति। अतः वदनं मुखं नाम चन्द्रः, कचतः केशपाशात् नाम राहोः, त्रस्यति राहुं दृष्ट्वा अत्यन्तं बिभेति इत्येवं रूपेण अर्थः वक्तव्यः। एवमेव वदनात् कुचमण्डलं त्रसति। कुचमण्डलं नाम कुचानाम् आकारः भवति वर्तुलाकारः। वर्तुलाकारपक्षी वर्तते, तस्य रात्रिसमये चन्द्रस्य दर्शनेन ते पक्षिणः अन्धाः भवन्ति। अतः रात्रिसमये वयम् अन्धाः भवेम इति भीत्या वदनात् मुखात् नाम चन्द्रात् कुचमण्डलं नाम पक्षिसमूहः त्रसति, अत्यन्तं भीतिं प्राप्नोति। एवमेव मध्यात् बिभेति नयनं। मध्यात् मध्यप्रदेशात् नाम मध्यस्त्रीणां मध्यप्रदेशः सिंहेन उपमीयते। यथा सिंहस्य मध्यभागः अत्यन्तं कृशः भवति, तद्वत् यासां स्त्रीणां मध्यभागः अत्यन्तं कृशः वर्तते, तत्र सिंह सादृश्यं स्वीक्रियते। अतः मध्यादित्यस्य अर्थः मध्यभागः इति नास्ति, सिंहादित्यर्थः। नयनं नाम कश्चित् पक्षी, नयनपक्षी, तस्य मध्यात् सिंहं दृष्ट्वा भीतिः भवति इत्यर्थः। एवमेव नयनात् अधरः समुद्विजति। नयनपक्षिणं दृष्ट्वा अधरः नाम अधरोष्ठः अत्यन्तं समुद्विजति। अधरः तावत् बिम्बेन उपमीयते, यतः बिम्बोष्ठः इति वदन्ति। एवञ्च अधरशब्दस्य बिम्बरूपार्थः स्वीक्रियते चेत् नयनात् नयनपक्षिणः सकाशे नयनपक्षिणं दृष्ट्वा अधरः बिम्बफलम् अत्यन्तं समुद्विजति, भीतिं प्राप्नोति इत्यावन् रूपेण अत्र श्लोकस्य अर्थः उच्यते चेत् तर्हि इदानीं तत्तद्धर्मारोपः क्रियते।
वदने नयनं तत्र कचतस्त्रस्यति वदनमित्यत्र वदने चन्द्रत्वारोपः। एवं कचतः इत्यत्र कचेषु राहुत्वारोपः एवं क्रियते। एवञ्च राहुत्वविशिष्टे कचत्वारोपात् राहुत्वविशिष्टत्वात् त्रासोपपत्तिः कचत्वादिना राहुत्वादिविशिष्टस्य बोधात् न त्रासाद्यन्वयानोपत्तिः चमत्कारसिद्धिश्च भवति। एवमेव अत्रापि हरिः एवं सूचयति। हरिः वदति एकमाहुरनेकार्थं शब्दमन्ये परीक्षकाः निमित्तभेदादेकस्य सार्वार्थ्यं तस्य भिद्यते सर्वशक्तेस्तु तस्यैव शब्दस्यानेकधर्मणः प्रसिद्धभेदाद्गौणत्वं मुख्यत्वं चोपचर्यते इति। अत्र इदानीं सन्देहः भवति, गौणमुख्यार्थबोधकाः शब्दाः एके एव भवन्ति। युगपत्स्वार्थप्रकाशने तु न प्रकरणादि रूपनिमित्तभेदात् इत्यादिना मूलं वर्तते। अत्र ननु प्रवृत्तिनिमित्त आरोपे अनेकार्थत्वाभावात् संयोगादिना विशेषस्मृतिः इति शब्दार्थस्य अनवच्छेदे विशेषस्मृतिहेतवः इति कारिकया विरोधः इति प्रवर्तते। अत्र श्लोके एकमाहुरनेकार्थं शब्दमन्ये परीक्षकाः इति अत्र गौणमुख्यार्थबोधकः शब्दः एक एव, नाम अयमर्थः गौणः अयमर्थः प्रसिद्धः इति गौणमुख्यार्थबोधकः शब्दः एक एव भवति। युगपत् स्वार्थप्रकाशने तु न प्रकरणादिरूपनिमित्तभेदात् सर्वशक्तेरित्यस्य व्याख्या अनेकधर्मणः इति। गोशब्दे गोत्वजातो प्रसिद्धः इति तत्र मुख्यः, वाहिकेत अप्रसिद्ध्या गौणः इति तदर्थः। इदानीं शङ्का जायते, यदि एकः शब्दः प्रसिद्धमर्थं बोधयति तथा आरोपादिना अन्यमर्थं बोधयति चेत् तर्हि संयोगो विप्रयोगश्च साहचर्यं विरोधिता इत्यादिरूपेण शब्दार्थस्यानवच्छेदे विशेषस्मृतिहेतवः इति पूर्वं निर्दिष्टरीत्या सर्वत्रापि प्रवृत्तिनिमित्त आरोपे अनेकार्थत्वाभावात् संयोगादिना विशेषस्मृतिः इति शब्दार्थस्यानवच्छेदे विशेषस्मृतिहेतवः इति कारिकया विरोधः प्राप्नोति खलु इति चेत् तथा नास्ति। अत्र हरिः एवं वदति, एकमाहुरनेकार्थं शब्दमन्ये परीक्षकाः निमित्तभेदादेकस्य सार्वार्थ्यं तस्य भिद्यते इति। सर्वशक्तेस्तु तस्यैव शब्दस्यानेकधर्मणः प्रसिद्धिभेदाद्गौणत्वं मुख्यत्वं चोपचर्यते। अस्य अर्थः, वैयाकरणाः अनेकार्थं शब्दम् एकम् आहुः। एक एव गोशब्दः सर्वेषाम् अर्थानां वाचकः। अर्थप्रकरणरूपात् शब्दान्तरेण सम्बन्धरूपाद्वा सर्वार्थबोधकत्वं नानाविधं भवति। तत्र अनेकधर्मणः नाम सर्वशक्तेः तस्यैव शब्दस्य प्रसिद्ध्यप्रसिद्धिभ्यां मुख्यत्वं गौणत्वं चोपचर्यते। गौणमुख्यार्थबोधकः शब्दः एक एव। युगपत्सर्वार्थप्रकाशनं तु न भवति, तत्र प्रकरणादिरूपनिमित्तभेदात्। गोशब्दः गोजातो प्रसिद्धः इति तत्र मुख्यः, वाहिके तु अप्रसिद्ध्या गौण इति तदर्थः। एवञ्च अनेन प्रघट्टनेन किं ज्ञायते इति चेत् शब्दाः मुख्यरूपेण कञ्चिदर्थं बोधयन्ति, तथैव अमुख्यरूपेणापि अन्यान् अर्थान् बोधयन्ति। तत्र लक्षणा इति यद्यपि इयं वृत्तिः सर्वैः अङ्गीक्रियते, किन्तु नागेशमते तावत् लक्षणा तु नास्त्येव। वैयाकरणानां मते शक्तिः व्यञ्जना इति वृत्तिद्वयमेव अङ्गीक्रियते। लक्षणावृत्तिस्तावत् शक्तौ एव अङ्गीकर्तुं, शक्तौ एव अन्तर्भावयितुं शक्यते इति नागेशस्य अभिप्रायः। तत्र कारणम् एतद्भवति, शब्दः बहून् अर्थान् बोधयति। तत्र केचन अर्थाः मुख्याः भवन्ति, केचन अर्थाः अमुख्याः भवन्ति।
यत्र यथा गौर्वाहिकः इत्यत्र गोशब्दः गोजातो प्रसिद्धः इति तत्र मुख्यः, वाहिके तु अप्रसिद्ध्या गौणः इति तदर्थः। तर्हि इयम् आशंका जायते, गोत्वानुषङ्गो वाहिके निमित्तात् कैश्चिदिष्यते अर्थमात्रे विपर्यस्तः शब्दस्वार्थे व्यवस्थितः इति। अत्र शब्द इदानीं शंका जायते, तर्हि शब्दार्थसम्बन्धस्य अनित्यत्वं स्यात् खलु? यदि एकः शब्दः मुख्यम् अर्थं बोधयति तथा अन्यमपि अर्थं बोधयति एवं रूपेण उच्यते चेत् कस्य शब्दस्य कस्मिन् अर्थे शक्तिः इति शब्दार्थसम्बन्धस्य अनित्यत्वं भवति इति चेत् तदानीं भर्तृहरिणा इयं कारिका उच्यते, गोत्वा अनुषङ्गो वाहिके निमित्तात् कैश्चिदिष्यते इति। अस्य अर्थः कैश्चित् नाम शब्दार्थसम्बन्धतत्त्वविद्भिः वाहिके गोत्वानुषङ्गः निमित्तात् जाड्यादिरूपात् इष्यते। शब्दः गोत्वमेव अभिधत्ते। गौः इत्यत्र मुख्यं गोत्वं, वाहिके तु उपचरितं। स्वार्थे जातिरूपे शब्दे वा व्यवस्थितः शब्दः अर्थमात्रं विशेष्यभूतं भेदं गतं भिन्नाधिकरणेषु आरोपितं गोत्वमेव सर्वत्र अर्थः, विशेष्यांशस्यैव तु भेदः इति भावः। शब्द एव प्रवृत्तिमिति पक्षे सः कदाचित् गोजातौ अनुषज्यते, कदाचित् वाहिके इति तन्मतेपि प्रसिद्ध्यप्रसिद्धिमूलकः गौणमुख्यविभागः। अर्थः अत्र विशेष्यभूतः, तदेव शब्दशक्यम् इति एकार्थ एव शब्दः इति अस्य कारिकाभागस्य भावः भवति। इदानीं शंका जायते, तर्हि ननु जडो वाहिकः इत्येवास्तु किं लाक्षणिकशब्दप्रयोगेण इति। किन्तु गौर्वाहिकः इत्यादौ लक्षणाफलं तु अतिजडत्वरूपसादृश्यप्रतीतिः। ननु सर्वत्रापि शक्यतावच्छेदक आरोपे लक्षणावृत्तिर्जघन्या, गौणीलक्षणा तु अतिजघन्या इति भेदानुपपत्तिः। उभयत्रापि आरोपस्य समत्वात् इति शंका जायते। तत्र मुख्यार्थसाक्षात् सम्बन्धमूल आरोपात् मुख्यार्थवृत्तिगुणसमानगुणत्वरूप परंपरा संबंधमूल आरोपः जघन्यः इति गौण्याः अतिजघन्यत्वं बोध्यम्। अस्यार्थस्त्वेवं वक्तुं शक्यते, शक्यार्थस्य यः साक्षात् सम्बन्धः तन्मूलकारोपापेक्षया मुख्यार्थवृत्तिर्यो गुणः जाड्यादिः तत्सदृशो यो गुणः वाहिकगतजाड्यादिः तद्गुणत्वरूप परंपरा संबंधमूलकः यः आरोपः सः जघन्यः इति। आरोपगतजघन्यत्व अतिजघन्यत्वमादाय वृत्तावपि तद्व्यवहारः इति। तर्हि शुद्धाभेदत्वेन अभिमतलक्षितलक्षणायामपि अतिजघन्यत्वापत्तिः, तत्रापि परंपरा संबंधमूलक आरोपसत्वात् इति प्रश्नः जायते। किन्तु अत्र गौण्यामेव च परंपरा संबंधः लक्षणाबीजं नान्यत्र। गौण्यतिरिक्तस्थले परंपरा संबंधस्य लक्षणामूलत्वाभावात् प्रयोजनं न लक्ष्यं संबंधाभावात् इति प्रकाशादावपि काव्यप्रकाशादावपि उक्तम्। इदानीं गंगायां घोषः इत्यादिषु गंगाशब्दस्य तीरे लक्षणा उच्यते। तत्रापि स्वल्पः भेदः वर्तते। तत्र गंगातटे घोषः इति प्रयोक्तव्ये गंगायां घोषः इति प्रयोगस्य फलं घोषाधिकरणे तटे अतिशयित शैत्य पावनत्व प्रतीतरूपं वाच्यं। तत्फलस्य शाब्दबोध विषयत्वं च न शक्त्या नापि लक्षणया वक्तुं शक्यम्। उभयोरपि शक्यार्थलक्ष्यार्थ उपस्थापनेन क्षीणशक्तिकत्वात् इति तादृशफलस्य शाब्दबोध विषयत्व सिद्धये व्यंजनावृत्ति स्वीकृता आलंकारिकैः।
यदि गौण्यतिरिक्तस्थले गङ्गायां घोषः इत्यादौ परम्परासम्बन्धोऽपि लक्षणाबीजं स्यात् तदा स्वशक्यवृत्ति अतिशयित शैत्यपावनत्वाश्रय संयुक्तवृत्तित्वरूपपरम्परासम्बन्धेन लक्षणयैव तद्बोधसम्भवे आलङ्कारिकप्रमाणभूता व्यञ्जनावृत्तिः भज्येत। अतः गौण्यामेव परम्परासम्बन्धः लक्षणाबीजं न तु अन्यत्र इति निर्धार्यते। एवञ्च गवादिशब्दानां व्यञ्जनया जाड्यादिरूपगुणबोधकत्वात् गुणवचनत्वेपि ततः प्राग् गुणवचनत्वाभावात् प्रकारे गुणवचनस्य इति न द्वित्वम् इति न तत्सूत्रस्थभाष्यविरोधः। अस्य एवं विवरणं वक्तुं शक्यते। ननु लक्षणाप्रयोजनस्य शाब्दबोधोपपत्तये व्यञ्जनावृत्तिस्वीकारे गवादिपदानां व्यञ्जनया अतिशयितजाड्यादिगुणवाचकतया प्रकारे द्विर्वचनस्य इति सूत्रेण द्वित्वं प्रवर्तते खलु इति सन्देहो जायते। तथापि अग्निर्माणवकः गौर्वाहीकः इत्यादौ सादृश्ये वर्तमानानां गुणवचनानाम् अग्निगवादिशब्दानां द्वित्वापत्तिमाशङ्क्य भाष्यकृता समाहितं सर्वत्र शब्दः प्रकारे वर्तमानः गुणवचनः सम्पद्यते। तत एवं विज्ञास्यामः प्राक् प्रकारात् यो गुणवचनः इति। प्रकारे वर्तमानात् प्राक् यो गुणवचनः यथा पटुः मृदुः इति नायं गोशब्दः अग्निशब्दो वा प्रकारे अर्थे वर्तमानात् प्राक् गुणवचनः किन्तु जातिवचनः इति नात्र द्वित्वापत्तिः। शक्यतावच्छेदकारोपपक्षे गुणवचनत्वाभावात् व्यञ्जनावृत्तिस्वीकारे तु गुणवचनत्वाच्च भाष्यकृत् शङ्का समाधानविरोधोऽपि नास्ति। गङ्गायां घोषः इत्यादौ गङ्गादिभिः घोषस्य अत्यन्तसामीप्ये सति गङ्गादौ तेरधर्मत्वारोपः गौतममहर्षिणा निरूपितः। तत्र गङ्गायां घोषः इत्यत्र गङ्गाप्रवाहे घोषस्य असम्भवात् गङ्गायाः तीरे घोषः इति तत्र अत्यन्तसामीप्यं विवक्षते चेत् गङ्गादौ तीरधर्मत्वारोपः गौतममहर्षिणा निरूपितः। गङ्गादिना घोषस्य व्यवहितसामीप्ये तीरे घोषत्वारोपः इति पतञ्जलियुक्तः। गौतमनिरूपितोऽप्यर्थः अयमर्थः स्वरितेनाधिकारः इति सूत्रे निरूपितः। तत्र हि स्वरितेन अधिकं कार्यं कर्तव्यम् इत्युपक्रम्य गङ्गायां गावः इत्युक्तम्। आधारोऽधिकरणमिति सूत्रे आधारपदे स्वरितत्वयोगेन अधिकं कार्यं कर्तव्यमिति बोध्यते। तेन सर्वावयवव्याप्य आधारत्वाभावेपि गङ्गायां गावः कूपे गर्गकुलम् इत्यत्र अधिकरणसंज्ञया सप्तमी सिद्ध्यति। एवञ्च गङ्गायां गावः इत्यत्र गङ्गायाम् आरोपितधिकरणत्वे सप्तमी प्रवर्तते। यत्र तु प्रकृतिप्रत्ययोर्लोपानुशासनं तत्र इयान् गर्गाः इत्यादौ प्रकृतिगर्भे अर्थे प्रत्ययस्य गर्गापत्यरूपे अर्थे प्रकृतेः साधुत्वं लोपानुशासनबलादिति वदन्ति। यथा अत्र नैयायिकाः गर्गाः इति प्रकृतिमात्रप्रयोगे प्रकृतेः प्रत्ययार्थविशिष्टे इयान् इत्यादि प्रत्ययमात्रप्रयोगे प्रकृत्यर्थविशिष्टे प्रत्ययस्य च लक्षणेति वदन्ति। किन्तु एतत् न समीचीनं। यत्र तु प्रकृतिप्रत्ययोर्लोपानुशासनं तत्र यथा अस्यापत्यम् इहि इत्युच्यते। तत्र आ इति प्रातिपदिकात् अपत्यार्थे आङस् इति षष्ठ्यन्तात् तस्यापत्यम् इत्यधिकारे अत ईत् सूत्रेण ई प्रत्ययः क्रियते। तत्र विभक्तेर्लोपानन्तरम् आ इति शिष्यते। इदानीं यस्येति च इट् सूत्रेण आ इति प्रकृतिभागस्य लोपः भवति इहि इति रूपं शिष्यते। अयञ्च इहि इति केवलं प्रत्ययः एव। एवमेव इयान् इत्यादिष्वपि
इदं शब्दात् घ प्रत्ययः तस्य इदं घस्य इय आदेशः इदम् इयत् इदं किमोरिस्कि इति इदं शब्दस्य स्थाने इय आदेशः अनन्तरं तस्य यस्येति च इट् सूत्रेण लोपः एवञ्च इयान् इति प्रत्ययभागः अवशिष्यते। एवमेव गर्गः इत्यादिषु गर्गः इति प्रातिपदिकात् बहुत्वविवक्षायां जस् प्रत्यये तत्र गर्गस्य गोत्रापत्यम् इति तत् इत्यादिषु यञोश्च इत्यादि सूत्रैः बहुत्वार्थविवक्षायां प्रत्ययस्य सम्पूर्णस्य लुग् विहितः। तर्हि किं रूपं भवति? गर्गाः इति रूपं भवति। एवञ्च एतादिषु यत्र तु प्रकृतिप्रत्ययोर्लोपानुशासनं तत्र इयान् गर्गाः इत्यादौ प्रकृतिगर्भे अर्थे प्रत्ययस्य एवं गर्गापत्यरूपे अर्थे प्रकृतेः साधुत्वं लोपानुशासनबलात् वैयाकरणैः कल्प्यते। अतः तत्र लक्षणायाः आवश्यकता नास्ति। यद्यपि नैयायिकाः लक्षणे इति वदन्ति किन्तु तस्य आवश्यकता नास्ति। अत एव भर्तृहरिः अपि एवं सूचयति, शास्त्रे क्वचित् प्रकृत्यर्थः प्रत्यये नाभिधीयते प्रकृतौ विनिवृत्तायां प्रत्ययार्थश्च धातुभिः। धातूनां प्रयोगेपि अहन् इत्यादिषु केवलं प्रकृतिभागः धातुभागः एव श्रूयते, प्रत्ययस्तु लुप्तः। एवं वारी मधु इत्यादिषु अपि प्रकृतिभागः एव श्रूयते, प्रत्ययभागः लुप्तः। क्वचित् प्रत्ययभागः एव श्रूयते, प्रकृतिभागः लुप्यते। सर्वत्रापि शास्त्रे क्वचित् प्रकृत्यर्थः प्रत्यये नाभिधीयते प्रकृतौ विनिवृत्तायां प्रत्ययार्थश्च धातुभिः। अतः अत्र लोपानुशासनबलात् तत्र साधुत्वं यत्र प्रकृतिमात्रम् अवशिष्यते तत्र प्रत्ययार्थसहित प्रकृत्यर्थे तस्याः प्रकृतेः साधुत्वम्। एवं यत्र केवलं प्रत्ययभागः शिष्यते तत्र प्रकृत्यर्थसहित प्रत्ययार्थस्य तस्मिन् प्रत्यये अपि साधुत्वं वैयाकरणैः अङ्गीक्रियते। एवञ्च अत्र लक्षणायाः आवश्यकता नास्ति। इदानीं द्विरेफशब्दः भ्रमरबोधकः इति सर्वत्र प्रसिद्धः। द्विरेफशब्दे लक्षणा इति व्यवहरन्ति नैयायिकाः। तद्विषये नागेशेन एवं विचारः क्रियते। द्विरेफपदं तु रूढिशक्त्या भ्रमरबोधकम् इति। अत्र एवं द्विरेफपदे नैयायिकाः लक्षणां कथयन्ति, किन्तु नागेशः तत्र अत्र लक्षणायाः आवश्यकता नास्ति इति तस्य अभिप्रायः। तथा हि द्विरेफपदं तु रूढिशक्त्या भ्रमरबोधकं। तत्र इतः पूर्वस्मिन् प्रकरणे शक्तिः त्रिधा भवति, रूढिः, योगः, योगरूढिः, केचन यौगिकरूढिः इत्यपि व्यवहरन्ति। तत्र द्विरेफपदं तु रूढिशक्त्या भ्रमरबोधकं। तत्र द्वौ रेफौ यस्य सः द्विरेफः इति अवयवार्थप्रतीतिः वर्तते खलु। अतः अवयवार्थप्रतीत्या द्विरेफशब्दः भ्रमरं बोधयति इति सामान्यरूपेण व्यवहारः वर्तते इति चेत् अवयवार्थप्रतीतिस्तु नास्त्येव। यथा रथन्तरादिपदवत् तत्र रथेन तरति इति विग्रहवाक्यमस्य नोच्यते, यतः रथन्तरशब्दः सामविशेषे रूढः। रथेन तरति इत्यर्थस्य अत्र असम्भवात् सः अर्थः अनन्वयी। अथवा द्वौ रेफौ यस्मिन् इति व्युत्पत्त्या योगशक्त्या रूढिशक्त्या वा बोधकत्वादेव भ्रमरपर्यायेषु द्विरेफपदस्य कोशेषु पाठः युज्यते। तथा चमरः मधुव्रतो मधुकरो मधुलिन् मधुपालिनः द्विरेफ पुष्पलिड्भृङ्ग षट्पदभ्रमरालयः इति निरूपयति। ननु द्विरेफपदं लक्षणया भ्रमरं बोधयति, भ्रमरपदं शक्त्या अलिरूपार्थं बोधयति इति वक्तुं शक्यं खलु इति शङ्का जायते। किञ्च तथा नास्ति। यतः मुख्यार्थबाधः, शक्यार्थसम्बन्धः, रूढिप्रयोजन अन्यतरच्चेति त्रयं लक्षणायां हेतुः। बाधप्रतिसन्धानं विनैव द्विरेफपदात् भ्रमरबोधेन लक्षणा इत्ययुक्तं। द्विरेफपदेन स्वाश्रयव्यवहितोत्तरत्वसम्बन्धेन रेफद्वयसम्बन्धित्वेन वा भ्रमरपद उपस्थितावपि
भ्रमर इति शक्ततावच्छेदकानुपूर्वीरूपेण उपस्थित्यभावात् अत्र बोधः न भवति। केचन अत्र नैयायिकाः लक्षितलक्षणेति व्यवहरन्ति। तथा हि द्विरेफपदघटकस्य उत्तरपदभूतस्य रेफपदस्य रेफद्वयसम्बन्धिनि भ्रमरपदे लक्षणा। एवञ्च शक्ततावच्छेदकानुपूर्वीरूपेण उपस्थितिस्सिद्धा। लक्षितञ्च भ्रमरपदं लक्षणया भ्रमररूपार्थं बोधयन्ति। लक्षितं यत् भ्रमरपदं तेन लक्षणया अलिरूपार्थबोधकत्वादेव अत्र लक्षितलक्षणेति व्यवहारः इति वदन्ति। न च लक्षितेन भ्रमरपदेन शक्त्यैव बोधसम्भवात् लक्षणा इति व्यर्थम् इति वक्तुं शक्यते। तथापि भ्रमरपदे लक्षणास्वीकारे द्विरेफपदे लक्षणारूपं वृत्त्यन्तरं स्वीक्रियते। तथा च द्विरेफं पश्य इत्यादौ भ्रमररूपार्थस्य द्विरेफपदनिष्ठलक्षितलक्षणारूप वृत्त्या उपस्थापितत्वेन तत्र द्वितीयार्थकर्मत्वस्य प्रकृत्यर्थान्वितस्वार्थबोधकत्वं प्रत्ययानामिति न्यायानुरोधेन कर्मत्व अन्वयानुरोधेन तदावश्यकत्वात् अयं न्यायः स्वीकरणीयः। भ्रमरपदे लक्षणायाः अभावे तु तदर्थस्य द्विरेफपदनिष्ठवृत्त्या अनुपस्थापितत्वेन तत्र कर्मत्वान्वयः न स्यादिति द्विरेफपदस्यैव लक्षितलक्षणा वृत्तिः। लक्षितस्य लक्षणा इति शब्दार्थः। एवञ्च द्विरेफपदं लक्षितलक्षणया अलिबोधकमिति वदन्ति, किन्तु एतन्न समीचीनं। द्विरेफपदेन लक्षणया भ्रमरपद उपस्थितावपि भ्रमर इति शक्ततावच्छेदकानुपूर्वीरूपेण उपस्थित्यभावात् बोधो न भवति। किञ्च उच्चरितशब्दयो प्रत्यायिकः नानुच्चरितः इति अणुदिट्सूत्रस्थभाष्यनियमेन भ्रमरपदस्य अनुच्चारितत्वेन तत्र लक्षणायां स्वीकृतायामपि बोधो नास्ति। ननु सर्वत्र उच्चरितशब्दयो प्रत्यायिकः इत्यङ्गीकारे मौनरूपेण पुस्तकपठनसमये जपादौ च बोधो न स्यात् इति चेत् तथा नास्ति। तत्रापि नाम पुस्तकदर्शनस्थलेपि मानसजपवत् सूक्ष्मतरताल्वादिव्यापारेण सूक्ष्मतरं स्वोच्चारणम् अस्त्येवेति न दोषः। जपे मन्त्राणां त्रैश्वर्येणेव ज्ञानस्य आवश्यकत्वात् तस्य च तत्तत्स्थानेषु उच्चदेशात्युपलभ्यमानरूपतया सूक्ष्मम् उच्चारणम् आवश्यकम्। इदमेव च स्मृतिषु मानसम् उच्चारणम् इत्युच्यते। पुस्तकदर्शनस्थलेपि मानसजपवत् सूक्ष्मतरताल्वादिव्यापारेण सूक्ष्मतरस्वोच्चारणम् अस्त्येवेति न दोषः। जपे मन्त्राणां त्रैश्वर्येणेव ज्ञानस्य आवश्यकतया तस्य च तत्तत्स्थानेषु उच्चदेशाद्युपलभ्यमानत्वरूपतया जपे सूक्ष्मम् उच्चारणम् इत्युच्यते। तथा च भरद्वाजः सूतके मृतके कुर्यात् प्राणायाममन्त्रकं तथा मार्जनमन्त्रांस्तु मनसा उच्चार्यमार्जयेत् गायत्रीं सम्यगुच्चार्य सूर्यायार्घ्यं निवेदयेत् इति। किञ्च मानसजपलक्षणे धिया यदक्षरश्रेणीं वर्णस्वरात् पदात्मिकाम् उच्चरेदर्थसंस्मृत्य सौक्तो मानसो जपः इत्यस्मिन् उच्चरेत् इत्युक्तम्। शक्ततावच्छेदकानुपूर्वीरूपेण उच्चरितस्य प्रत्यायिकत्वादेव ऋगित्युक्ते तात्पर्यवशात् विशिष्टसन्निवेशायाः अग्निमीळे इत्यादिकायाः ततो बोधेपि ततः नार्थप्रत्ययः उच्चारणाभावात्। एवमेव गा मानया इत्याह इत्यादौ अनुकरणेन अनुकार्यप्रतीतावपि न ततः अर्थबोधः उच्चारणाभावात् इत्यनुभवसिद्धः। किञ्च द्विरेफपदेन उपस्थापितभ्रमरपदस्य बोधकत्वे अतीतनागतानां पदानां वृत्त्यनाश्रयतया वृत्त्याश्रयत्वेन ज्ञानस्य दुरूपादत्वं तदानीं पदाभावात्। पदेषु अतीतत्वादि च उच्चारणक्रिया नाशादिना
నష్టత్వం అనుత్పన్నత్వం చ. నష్టాభివ్యక్తికత్వం అనుత్పన్నాభివ్యక్తికత్వం వా. యథా ఘ్రాణేంద్రియగృహీతస్యైవ గంధస్య సుఖాదిజనకత్వం న స్మృతస్య. యథా వా మహతః పటహాదిశబ్దస్య కర్ణపీడాజనకత్వం శ్రుతస్యైవ న స్మృతస్య. తథా పదానాం బోధజనకత్వం శ్రుతానామేవ న తు యథాకథంచిత్ ప్రతీతానాం. యథా తత్ర సుఖాదిజనకతావచ్ఛేదక వైజాత్యేన తేషాం నాణ్యతోగ్రహః తథా ప్రకృతేపి భ్రమరపదే వర్తమానకాలిక శ్రావణ ప్రత్యక్ష విషయీభూత ఆనుపూర్వీరూప ప్రకరణతావచ్ఛేదకీభూత ధర్మస్య అభావాత్ న బోధజనకత్వం తస్య పదస్య. ఉచ్చారితస్యైవ ప్రత్యాయకత్వాత్ పరోక్షే లిటి సూత్రే పరోక్షే ఇతి న ధాతోర్విశేషణం శబ్దరూపస్య తస్య పరోక్షత్వా సంభవాత్ ఇది భాష్యకయేటయోః ఉక్తం. నచ స్వబోధ్యపదవాచ్యత్వ సంబంధేన ద్విరేఫపదం లక్షణయా భ్రమరం బోధయతి ఇతి యుక్తం. తథా హి స్వం ద్విరేఫపదం తద్బోధ్యం భ్రమరపదం తద్వాచ్యత్వం భ్రమరరూపే అర్థే ఇతి తత్సంబంధసత్వాత్ బోధకత్వం స్యాత్ ఇది వక్తుం శక్యతే. ఇది చేత్ తథా నాస్తి అనుపత్తి ప్రతిసంధానం వినాపి బోధాత్. గౌణ్యతిరిక్తస్థలే సాక్షాత్ సంబంధస్యైవ లక్షణాబీజత్వాచ్చ. ఏవంచ ద్విరేఫపదమేవ నిరూఢలక్షణయా స్వబోధ్యపదవాచ్యత్వ సంబంధేన భ్రమరం బోధయతి ఇతి యత్ మతం వర్తతే తత్ నిరస్తం భవతి. తస్మాత్ శక్యతావచ్ఛేదకారోప ఏవ లక్షణ ఇది సిద్ధౌ శక్తి విశేషరూపైవ లక్షణ నతు అతిరిక్తేతి విశేషరూపేణ తాం ఆదాయ కార్యకారణభావాది కల్పనం నైయాయికానాం వృథా ప్రయాసః ఇది నాగేశాభిప్రాయः. ఏవంచ వైయాకరణమతే శక్యతావచ్ఛేదకారోప ఏవ లక్షణ ఇత్యంగీక్రియతే. తత్ర నైయాయికానాం తథా మీమాంసకానాం మతమపి తత్ సామాన్యరూపేణ ప్రదర్శ్య నాగేశేన అంతే తావత్ సిద్ధాంతరూపేణ శక్యతావచ్ఛేదకారోప ఏవ లక్షణ ఇది స్వసిద్ధాంతం ప్రకటితవాన్.